नमस्कारः मित्राणि। कर्नाटकराज्ये वयं मकरसङ्क्रमणपर्वणः दिने पूजासमये देवाय निवेदयितुम् ईदृशं गुडतिलमिश्रणं कुर्मः। अतः अहमत्र लघुखण्डगुडान् स्वीकृत्य छिन्नभिन्नैः कर्तयन्ती अस्मि। ग्रामीणप्रदेशे जनाः कीदृशीं कर्तरीम् उपयुज्य पूगीफलं कर्तयन्ति, तादृशीमेव कर्तरीम् उपयुज्य अहमत्र गुडं कर्तयन्ती अस्मि। पश्यन्तु, अहं गुडखण्डान् कर्तितवती अस्मि। मम कृते 1 किलोमितं गुडतिलमिश्रणं कर्तुम् एतावत् छिन्नभिन्नकृतगुडखण्डाः पर्याप्ताः। श्वः प्रातःकालतः सायङ्कालपर्यन्तम् अहम् एतान् शकलीकृतान् गुडखण्डान् आतपे शोष्ठुं स्थापयामि। भवतां प्रदेशे मकरसङ्क्रमणपर्वन् कथमाचरन्ति, किं कुर्वन्ति इति मामपि सूचयन्तु। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।